वज्रणखाय विद्महे तीक्ष्णदग्गुष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् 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 वज्रणखाय विद्महे तीक्ष्णदग्गुष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्ष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्
वज्रणखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि